श्री गायत्री अक्षरवल्ली स्तोत्रम्। तत्कारं चम्पकं पीतं ब्रह्मविष्णुशिवात्मकं शान्तं पद्मासनारूढं ध्यायेत् स्वस्थानसंस्थितं सकारं चिन्तयेच्छान्तम् अतसि पुष्पसन्निभं पद्ममध्यस्थितं काम्यमुपपातकनाशनं विकारं कपिलं चिन्त्यं कमलासनसंस्थितं ध्यायेच्छान्तं द्विजश्रेष्ठो महापातकनाशनं तुकारं चिन्तयेत् प्राज्ञ इन्द्रनीलासमप्रभं निर्दहेत् सर्वदुःखस्तु ग्रहरोगसमुद्भवं वकारं वह्निदीपाभं चिन्तयित्वा विचक्षणः भ्रूणहत्याकृतं पापं तत्क्षणादेव नाशयेत् रेकारं विमलं ध्यायेच्छुद्रस्फटिकसन्निभं पापं नश्यति तत् क्षिप्रमगम्याग मनोद्भवं निकारं चिन्तयेद्योगी विद्युद्वल्लीसमप्रभम् अभक्षभक्षं पापं तत्क्षणादेव नश्यति यङ्कारं तारकावर्णमिन्दु शेखरभूषितं योगिनां वरदं ध्यायेत् ब्रह्महत्यागनाशनं बकारं कृष्णवर्णं तु नीलमेघसमप्रभं ध्यात्वा पुरुषहत्यादि पापं नाशयति द्विजः गोर्कारं रक्तवर्णं तु कमलासनसंस्थितं तं गोहत्याकृतं पापं नाशयेच्च विचिन्तयन् देकारं मकरश्यामं कमलासनसंस्थितं चिन्तयेत् सततं योगी श्रीहत्यादहनं परं वकारं शुक्लवर्णं तु जाजेपुष्पसमप्रभं गुरुहत्याकृपं पापं ध्यात्वा दहति तत्क्षणात् स्यकारं च तदा पीतं सुवर्णसदृशप्रभं मनसा चिन्तितं पापं ध्यात्वा दहति निश्चयं दीकारं चिन्तयेत् शुभ्रं कुन्दपुष्पसमप्रभं पितृमातृवदात् पापान् मुच्यते नात्र संशयः मकारं पद्मरागाभां चिन्तयेत् दीप्ततेजसं पूर्वजन्मार्जितं पापं तत्क्षणादेव नश्यति हिकारं शङ्खवर्णं च पूर्णचन्द्रसमप्रभम् अशेषपापदहनं ध्याये नित्यं विचक्षणः धिकारं पाण्डुरं ध्यायेत् पद्मस्योपरि संस्थितं प्रतिग्रहकृतं पापं तत्क्षणादेव नश्यति योकारं दक्षवर्णं तु इन्द्रगोपसमप्रभं ध्यात्वा प्राणिवदं पापं दहत्यग्रिरिवेन्धनं द्वितीयश्चैव यः प्रोक्ता योकारो रक्तसन्निभः निर्दहेत् सर्वपापानि नान्यैः पापैश्च न लिप्यते नकारं तु मुखं पूर्वमादित्योदय सन्निभं सकृद्ध्यात्वा द्विजश्रेष्ठ सगच्छेदेश्वरं परं नीलोत्पलदलश्यामं प्रकारं दक्षिणाननं सकृद्ध्यात्वा द्विजश्रेष्ठ सगच्छेदैष्णवं पदं श्वेतवर्णं तु तत्पीतं चोकारं पश्चिमाननं सकृद्ध्यात्वा द्विजश्रेष्ठ रुद्रेण सह मोदते शुक्लवर्णेन्दु सङ्काशं दकारं चोत्तराननं सकृद्ध्यात्वा द्विजश्रेष्ठ सगच्छेद्ब्रह्मणः पदं यात्कारस्तु शिरः प्रोक्तश्चतुर्थवदनप्रभः प्रत्यक्षफलदो ब्रह्मा विष्णुरुद्रात्मकः स्मृतः एवं ध्यात्वा तु मेधावी जपं होमं करोति यः न भवेत् पातकं तस्यामृतं किं न विद्यते साक्षात् भवत्यसौ ब्रह्मा स्वयंभूः परमेश्वरः इति श्रीगायत्री अक्षरवल्ली स्तोत्रम्।